श्रीमद् वाल्मीकि रामायणम् आरण्यकाण्डम् तृतीयः सर्गः। तद्रक्षः पृष्ठे रामे स्वात्मनः क्षत्रोत्पन्नत्वात् पराभिभविष्णुत्वं कथयत्यात्मनः कुलनामनि पथयन् विराधः सीतां विमुच्य पलायेतां भवन्ताविति ब्रुवन् रामभाना विहतः सीतामवरोप्य तावेव स्कन्दे कृत्वा वनमहागाहत। इत्युक्त्वा लक्ष्मणश्रीमान् विराधे प्रहसन्निव को भवान् वनमप्येत्य चरिष्यसि यथा सुखम् अथोवाच पुनर्वाक्यं विराधः पूरयन् वनम् पृच्छतो मम हि ब्रूतं कौयुवां क्व गमिष्यतः। तमुवाच ततो रामो राक्षसं ज्वलिताननं पृच्छन्तं सुमहातेजा इक्ष्वाकुकुलमात्मनः क्षत्रियौ वृत्तसम्पन्नौ विद्धिनौ वनगोचरौ त्वां तु वेदितुमिच्छावः कस्त्वं चरसि दण्डकान्। तमुवाच विराधस्तु रामं सत्यपराक्रमं हन्त वक्ष्यामि ते राजन् निबोधत् मम राघव पुत्रः किल जवस्याहं माता मम शतग्रदा। विराध इति मामाहुः पृथिव्यां सर्वराक्षसाः तपसा चाभि सम्प्राप्ता ब्रह्मणो हि प्रसादजा शस्त्रैना वध्यता लोके अच्छेधाम्येभि येभिद्य त्वमेव च उत्सृज्य प्रमदामेनामनयो अनपेक्षौ यथा गतं त्वरमाणौ फलायेथां वां जीवितमाददे। तं रामः प्रत्युवाचेदं कोपसंरक्त लोचनः राक्षसं विकृताकारं विराधं पापचेतसम् क्षुद्रदिग्ध्वां तु हीनार्थं मृत्युमन्वेषसे ध्रुवं रणे प्राप्स्यसि सन्तिष्ठ न मे जीवन् विमुक्ष्यसे। ततः सज्यं धनुः कृत्वा रामः सुनिशितान् शरान् सुशीघ्रमभि सन्धाय राक्षसं निजगानः धनुषा जागुनत् पता सप्तबाणान् मुमोचः रुक्मपुङ्खान् महावेगान् सुपर्णानिल तुल्यगान् ते शरीरं विराधस्य भित्वा बर्हिना वाससः निपेतुषी क्षोणिता दिग्धा धरण्यां पावकोपमाः सविद्धो न्यस्य वैदेहीं शूलमुद्यम्य राक्षसः अभ्यद्रवत् सुसंक्रुद्धस्तदा रामं स लक्ष्मणं सविनद्य महानादं शूलं शक्रध्वजोपमं प्रगृह्या शोभत तदा व्यात्तानन इवान्तकः। अथ तौ भ्रातरौ दीप्तं शरवर्षं ववर्षतुः विराधे राक्षसे तस्मिन् कालान्तकयमोपमे अप्रहस्य महारौद्रः स्थितत् वाजृम्भय अजृम्भत राक्षसः जृम्भमानस्य ते बाणाः कायान्निष्पेतुराशुगाः स्पर्शातु वरदानेन प्राणान् संरोध्य राक्षसः विराधशूलमुद्यम्य राघवावभ्यधावत। तच्छूलं वज्रसङ्काशं गगने ज्वलनोपमं द्वाभ्यां शराभ्यां चित्त
चेद रामशस्त्रभृताम्बरः तद्रामपि शिखैच्छिन्नं शूलं तस्यापतद्भुवि पपाताशनिना छिन्नं मेरोरिव शिलातलं तौ खड्गौ क्षिप्रमुद्यम्य कृष्णसर्पा विबोध्यतो तूर्णमापेत तुस्तस्य तदा प्रहरतां बलात् सवद्यमानः सुभृशम् भुजाभ्यां परिगृह्यतौ अप्रकम्प्यौ नरव्याघ्रौ रौद्रः प्रस्थातुमेच्छत तस्याभिप्रायमाज्ञाय रामो लक्ष्मणमब्रवीत् वहत्य अमलं तावत् पथानेन तु राक्षसः यथा चेच्छति सौमित्रे तथा वहतु राक्षसः अयमेव हि नः पन्था येन याति निशाचरः स तु स्वबलवीर्येण समुत्क्षिप्य निशाचरः बालाविव स्कन्दगतौ चकारातिबलोद्धतः तावारोप्य ततः स्कन्दं राघवौ रजनीचरः विराधो विनदन्धो घोरं जगामाभिमुखो वनं महामेपनिभं प्रविष्टो द्रुमैर्महाद्भिर् विविधैः रूपेतं नानाविधैः पक्षिकुलैर्विचित्रं शिवायुतं व्यालमृगैर्विकीर्णं वनं महोमेपनिभं प्रविष्टो द्रुमैर्महद्भिर्विविधैरुपेतं नानाविधैः पक्षिकुलैर्विचित्रं शिवायुतं व्यालमृगैर्विकीर्णम् इत्याशे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये अरण्यकाण्डे तृतीयः सर्गः।